Namaste devotees. Today it is Margashirsha Shukla Ekadashi. This Ekadashi is also called as Mokshada Ekadashi. Another speciality of this day is that today Siddhi Yoga has come on this Ekadashi. So I have chanted a very rare and powerful Kamalapati mantra. Kamalapati is another name of Lord Sri Hari Vishnu. By listening to this mantra today with devotion for 108 times each in the morning and evening, all difficulties of life will be destroyed permanently. Salvation will be obtained from birth and death cycle, and also because of Siddhi Yoga, success will be obtained and enormous wealth will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Namo Narayana. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. Om Kamalapataye Namaha. Marana janma jara bhaya mochanam bhajatare manujaha kamalapatim. ॐ कमलापतये नमः। मरणजन्मजराभयमोचनं भजत रे मनुजाः कमलापतिम्। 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 ॐ कमलापतये नमः।